जनानुद्दिश्य जनानाम् उपरि कठिनसटनरेन्द्रः तावकान् श्लोकपाशान् जठर पिठर पूर्ति जातु मां संगिरद्धो दृढ़त दृढ़तमस्के मा च संसारकूपे पडत सडजिदुक्तिः आश्रमानीतमुक्तिः। अयं श्लोकः किं कथयति इत्युक्ते जनानुद्दिश्य कथयति। गुरुकानगर जनानुद्दिश्य किं कठिनसटनरेन्द्रः ये जनाः भवन्तः सर्वे कठिनाः निष्ठुराः वर्तन्ते अतः एव अतीव दुस्तराः शतः इति वायुः तादृशकिरणे वञ्चकाः ये नरेन्द्राः। नरेन्द्रः इत्युक्ते राजानः। राजा तेषां तावकाः नाम केवलं राज्ञां तावत् श्लाघं प्रशंसकं तावत् निन्द्यं श्लोकपाशान् इति लोके उच्यते। उदरनिमित्तं बहुकृतवेषम् इत्युच्यते। तादृश उदरपूर्ति एव कदाचित् मां सङ्गिरद्धं माम् उच्चारयन्ति। तादृशं दृढतमस्के दृढं नाम अत्यन्त अज्ञानं तादृश संसारकूपे मा लुटत मा तिष्ठन्तु। कुतः इत्युक्ते पठत सडजिदुक्तिः आश्रमानीतमुक्तिः। आश्रमेण आयासेनैव मुक्तिः प्राप्तुं षडगोपमुनेः उक्तिः वर्तते। तिरुवायुमொழி इति प्रबन्धः वर्तते। तस्य पठनं कुर्वन्तु इति वदति। नाम केवलं राज्ञां पूजनं तावत् कीर्तनं तावत् व्यर्थं। सडरिपुगुरोः नाम नम्माழ்वार् इति एतेषां प्रबन्धस्य अध्ययनेन किं भवति इत्युक्ते अस्माकं मुक्तिः भवितुमर्हति इति वदति। श्लोकार्थः अवगतो वा? अवगतं स्वामी। त्यागराजकीर्तने नीतिशालसुखमा कृशाणुमहामन्त्रे कथयति अनुसटकोपाय त्वं प्रणतिं प्राप्ताय बाबुकोपाय त्वं विमलमते कुरुकायान् निरसितुं मम्हो विराजते कुरुकायाम्। कृशाणुम् आहूय कथयति हे विमलमते। विमलमते इत्युक्ते शुद्धबुद्धिमान् हे कृशाणो त्वं किं करोति कायात् अम्भः पापं निरसयितुं तव शरीरात् पापं निरसयितुं भावुकः कुशल उपायः तदा तादृशं प्राप्तुं भावुकं शब्दः तावत् पुल्लिङ्गत्वेनापि वर्तते। कुरुकायां विराजते षडगोपाय मुनिं प्रणतिं कुरु। नाम यः तावत् कुरुकापुर्यां वसति षडगोपमुनिः तादृश गुरुकापुर्यां विराजमानानां षडगोपाय मुनेः कृते यदि भवान् प्रणतिं करोति तर्हि भवताम् अंशः पापः अवश्यं विनाशितो भवति। षडगोपं मुनेः प्रणामेन भवतां सर्वमपि पापं दूरीक्रियते इति अस्य श्लोकस्य तात्पर्यमस्ति। पुनः वदामि अनन्तरश्लोकः किम् बकुलाभरणीयानां घातानां सन्मुखेन भरणीयानां हरिगृहमध्ये तारस्वरेण पुनते प्रपञ्चमध्ये तारः। सतां नाम सत्पुरुषाः ये वर्तन्ते सद्विद्यादि संस्कार न उत्तमजनाः वर्तन्ते तेषां सत्पुरुषाणां सद्विद्यादि संस्कार उत्पन्न सत्पुरुषाणां हरणीयानाम् अकुलाभरणः इति षडगोपमुनेः इति नामान्तरं वर्तते। अकुलाभरणीयानां
षडगोपमुनेः ये तत्र अनुसारिणा वर्तन्ते तेषाम् अथवा षडगोपमुनेः या गाथा सहस्रगाथा वर्तन्ते तेषाम् हरिगृहमध्ये भगवतः देवालयेषु तावत् एतावत् तारस्वरेण अध्येतारः भवन्ति। तारस्वरेण नाम अत्यन्त उच्चस्वरेण ये अध्ययनं कुर्वन्ति तेषां संसारं पुनः पवित्रीक्रियते। अतः एव देवालयेषु दिव्यप्रबन्धादीनाम् अध्ययनं क्रियते इति तात्पर्यम्। दिव्यप्रबन्ध पारायणस्य इदमेव तात्पर्यं भगवतः स्तोत्रकरणम्। अतः षडगोपमुनेः याः गाथाः वर्तन्ते तासां सर्वासामपि विष्णुमन्दिरेषु उच्चस्वरेण पाठनं क्रियते चेत् समस्तस्यापि विश्वस्य जगतः क्षेमं भवति, मङ्गलं भवति इति श्लोकस्य तात्पर्यं। पुनः एकवारं श्लोकं पठामि। बकुलाभरणीयानां गाथानां सन्मुखेन भरणीयानां हरिगृहमध्ये तारस्वरेण पुनते प्रपञ्चमध्ये तारः। अनन्तरश्लोकः किम् इत्युक्ते विरक्तेरास्तानि मधुमदन भक्तेर्नटनभूत् विमुक्तेः निःश्रेणी सुकृतपरिपक्वके फलमसौ प्रपत्तेरुद्यानक्षितिरकृतकोक्तेः प्रियसखी चिदङ्कुरक्षोणी प्रकुलधरवाणी विजयते। अत्र वकुलाभरणस्वामिनः या गाथा वर्तते, वाणी वर्तते, तस्याः तत्र विशेषः किं विरक्तेरास्तानि। विरक्तिः नाम वैराग्यस्य सभा वर्तते। तादृशरूपेण वैराग्यसभा मधुमदनभक्तेः। मधुमथनं नाम विष्णुभक्तौ नटनभूः। नटनं नाम रङ्गभूमिः वर्तते। अनन्तरं विमुक्तेः निःश्रेणी मोक्षस्य सोपानं वर्तते। सुकृतपरिभक्तेः फलमसौ पुण्यकर्मणः फलं भवति। एवं प्रपत्तेरुद्यानं प्रपत्तेः प्रपत्ति शरणागतिरक्षणस्य उद्यानं भवति, उपवनभूमिः वर्तते। अकृतकोक्तेः प्रियसखी अकृत्रिमा वेदस्य प्रियसखी भवति। चिदङ्कुरक्षोणी चिन्मयरूप चिदः ज्ञानस्य उत्पत्तेः अयं क्षोणी उत्पत्तिभूमिः वर्तते। एतादृशरूपेण वकुलधरवाणी वर्तते, विजयते। अतः वकुलधरवाणेः प्रशंसा अस्मिन् श्लोके कृता अस्ति। विरक्तेरास्तानि वाणी मधुमदनभक्तेः नटनभूः वाणी विमुक्तेः निःश्रेणी वाणी सुकृतपरिपाक्तेः फलम् एवं प्रपत्तेरुद्यानं क्षितिरकृतकोक्तेः प्रियसखी चिदङ्कुरक्षोणी वकुलधरवाणी वर्तते। इति वकुलधरवाणी इत्यस्य एतानि विशेषणानि तत्र कविना कृतमस्ति। समन्तादवलोक्यम् इतस्ततः सर्वत्र दृष्ट्वा आनन्दं वदति। अभ्यस्तवेदमूलिभ्यो सद्भ्यस्तत्वबुभुत्सया कुरुकापुरवासिभ्यो कुरु कामं नमस्क्रियाः। हलो अभ्यस्तवेदमूलिभ्यः नाम अभ्यस्तवेदमूलिभ्यः नाम ये तावत् तत्त्वबुभुत्सया तत्त्वज्ञानार्थं ये तावत् आत्मयाथात्मज्ञानसम्पादनार्थम् अभ्यस्ताः वेदमूलयः। वेदमूलिं नाम वेदस्य शिरोभूतं किम्? वेदस्य शिरोभूतं किम् इत्युक्ते उपनिषदः। तद् गुरुकुलपुरवासिभ्यः गुरुकुलपुरे ये वासं कुर्वन्ति तेषां यथेष्टं नमस्कारान् कुरु इति। नाम तत्त्वज्ञानार्थम् एतावत् गुरुकापुरे विद्यमानाः उपनिषदाम् अध्ययनं कृतवन्तः तेभ्यः गुरुकापुरवासिभ्यः नमस्कारं करोतु इति विश्वावसुः कृशाणुं बोधयति। कृशाणुः सत्यं एवं तथापि पुनः अधिपतितश्रुतिस्मृतयः यतयोपि कतिचत्र वर्तन्ते इति भाति इति नादिमानीयता इति बहुदुक्तम् अङ्गीक्रियते सत्यं। तथापि अतिक्रमित श्रुतिस्मृतिवेदयः सन्यासिनः गुरुकानगर्यां वर्तन्ते। अतः
अतः नाम एतावत् धर्मशास्त्रं परिपालनं न कृतवन्तः ते तावत् अत्र यदि सुराः वर्तन्ते तादृशपुरुकाप्रियाः नमस्कारः मया किमर्थं कर्तव्यम् इति एषः कथयति। न सन्ध्यासु स्नानं त्रिषु च कमण्डलुभिर्तिर् न चतुर्मास्यादिव्रतमपि न भिक्षाटनविधिः न लिप्सास्त्यागो न च परिपठनम् उपनिषदाम् यदि स्त्वं नेतेषां श्रुतिमतमतिक्रम्य कृचरताम्। भजन्तु तिसृषु सन्ध्या न क्रिया कालत्रयेपि सन्ध्यावन्दनं कर्तव्यं न क्रियते स्नानं न कृतम् एवं कमण्डलुभिद्धिः न कमण्डलुधारणं न कुर्वन्ति अनन्तरं चातुर्मास्य व्रतं न कुर्वन्ति न भिक्षाटनं न कुर्वन्ति। चातुर्मास्य व्रतं सन्ध्यावन्दनं न क्रियते स्नानं न क्रियते कमण्डलुधारणं न क्रियते अनन्तरं चातुर्मास्य व्रतं न कुर्वन्ति भिक्षाटनं न कुर्वन्ति लिप्सायाः त्यागः न पुत्रेषणायाश्च वित्तेषणायाश्च दारेषणायाश्च त्यागः सन्न्यासः इति श्रुतिर्वदति। तादृशलिप्सायाः इच्छायाः अपि त्यागः न कृतः। परिपठनं च उपनिषदं न उपनिषद्भागस्यापि अध्ययनं न कृतम्। एवं श्रुतिमतम् अतिक्रम्य वेदोक्तं यद् वर्तते तद् अतिक्रम्य ये वर्तन्ते तेषां तावत् यदित्वं कथं भवति यदि धर्मः कुत्रापि नास्ति तेषां यत्किमपि नास्ति एकैकमपि नास्ति तर्हि तेषां कथमहं नमस्कारं करोमि तादृशभूमिम् अहं नमस्कारं कथं करोमि इति कृशाणुः पृच्छति। श्लोकार्थो अवगतो वा? न सन्ध्यासु स्नानं त्रिसृषकमण्डलभिधृतिः न चातुर्मास्यादिव्रतं भिक्षाटनविधिः न लिप्सायास्त्यागो न तपरिपठनं च उपनिषदाम् यदि स्त्वं चेतेषां श्रुतिमतमतिक्रम्य चरताम्। स्वामी एतावत्पर्यन्तमस्तु। திரு